नमस्कार, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। शरणं करवाणि शर्मदन्ते चरणं वाणि चराचरोपजीव्यं करुणामसृणैः कटाक्षपातैः कुरु मामम्ब कृतार्थसार्थवाहम्। वैदर्भीजानि असकृत् पाञ्चालीजानि पूजितः गौडीं रीतिं सुमधुरां दद्यान्नः नन्दनन्दनः। महतः प्रमोदस्य अयम् अवसरः संस्कृतशौर्यं वाराणसीतः तर्हि वाराणसीतः अयं कार्यक्रमः आयोजितो भवति। तत्र समग्रे भारते ये केचन विद्वांसः सन्ति, तेषां प्रवचनानि एतावत्पर्यन्तम् अस्माकं वाराणसीतः ये केचन समागताः सन्ति, तेषां सर्वेषामपि समग्रं भाषणं मौखिक इन्द्रजालरूपेण तत्र अस्माभिः स्वीकर्तुं शक्यते इति यदा कथितं, तदनुरूपं मदीयः परिचयः दत्तः। तत्र मम विषयः अस्ति साहित्यम् इति। साहित्यम् इत्यस्य कः अर्थः, कुत्र प्रयुज्यते, अस्य किं महत्त्वम्, एतादृशां सर्वेषामपि विषयाणां चर्चा अधुना विधास्यते। अत्र साहित्यशब्दमेव स्वीकुर्मः तर्हि सहितस्य भावः साहित्यम् इति विग्रहवाक्यं कर्तुं शक्यते। तदनुरूपेण हितेन सह वर्तते इति सहितं, तस्य भावः साहित्यम् इत्यागतम्। हितं नाम उपदेशः अथवा रसः इति उच्यते। यः आनन्द एव समग्रतया हितं भवति सर्वेषां जनानां, तादृशम् आनन्दं कुतः वयम् अनुभवामः चेत् रस एव इति वक्तुं शक्यते। अयञ्च रसः कीदृशः इति चेत् तदुच्यते, तत् रस्यते इति रसः इत्यनेन आस्वाद एव रसः। तर्हि तत्र अनुभूतिप्रकारः कथं भवति इति चेत् चित्तैकाग्र्येण भवति। चित्तञ्च रजसा तमसा च आवृतं भवति। रजस्तमसि अपनीय सत्वोद्रेकः यदा भवति, तदानीमेव अयं रसानन्दः अनुभूतुं शक्यते। तेन च रसेन सहितः रसेन सह वर्तते इति हितेन सह वर्तते इति सहितशब्दः आगतः अस्ति। तस्य भावः साहित्यम्
एवं रूपेण इतरकलानाम् अपेक्षया इतरविद्यानामपि अपेक्षया यत्र च केवलचिद्घनरूपः आनन्द एव अनुभूयते स एव तेन आनन्देन सह वर्तते इति साहित्यम् इति शब्दः आगतः इति वक्तुं शक्यते। अत एव समग्रतया वयं साहित्यं वेदकालात् एतावत्पर्यन्तं वयम् अनुशीलयामः। वेदमन्त्रेष्वपि अयम् आनन्दः अनुभूयते। तदुच्चारणेन तदर्थज्ञानेन तत् पारलौकिकचिद्घनस्य प्रकाशस्य आनन्दस्य अनुभवेन च इदं जायते इति वेदेष्वपि इदं साहित्यं वर्तते इति वक्तुं शक्नुमः। तर्हि एतावदागतं चेत् तर्हि ईदृशः रसः कथं जायते कुत्र जायते इति प्रश्ने सर्वप्रथमं भरतेन नाट्यशास्त्रे नाट्याङ्गानि विवृण्वता रसाः भावाः अभिनयाः धर्मी वृत्तिः प्रवृत्तिः सिद्धिः स्वरः आतोद्यं गानं रङ्गः इति 11 नाट्यस्य अङ्गानि भरतेन प्रतिपादितानि। एतन्माध्यमेन अस्माकम् आनन्दः जायते। कथम् आनन्दः जायते इति चेत् तत्र वर्णनेन अभिनयेन च यः कश्चन रसिकः भवति तेन आनन्दः अनुभूयते। अत एव आस्वाद्यते रस्यते इति कर्मकर्तृप्रयोगेन रस एव साहित्यस्य मर्म भवति इति ज्ञातुं शक्यते। तर्हि साहित्यस्य मर्मणा वयं रसानन्दमेव अनुभवामः। इतः आरब्धः साहित्यशास्त्रस्य विषये इदं शास्त्रत्वेन परिणतं भवति। तर्हि शास्त्रं नाम प्रयोजनकारी भवति। तर्हि पुरुषार्थाः कथम् उत्पद्यन्ते इत्यत्र रसे एव वर्तते इति ज्ञातुं शक्यते। तर्हि तादृशः एव रसः तत् चिद्विशिष्टः रत्यादिरेव रसः इति अवगम्यते। जगन्नाथादिभिः एवमेव उक्तः। तर्हि तादृशं साहित्यं रसे एव वर्तते इति कृत्वा साहित्यशास्त्रे सम्प्रदायाः समागताः सन्ति। तेषु सम्प्रदायेषु सर्वप्रथमं भरतस्य रससम्प्रदायः प्रसिद्धः जातः। एवं रूपेण तत्र रसस्य निरूपणं कुर्वता लौकिकरसन्यायेन यथा षाडवादिरसेषु मधुराम्लकटुकषायतिक्तभेदात् षड्विधरसेषु विद्यमानः रसशब्दः आस्वादनेन तत्र शृङ्गारादिषु प्रवर्तते इति तेन कथितम्। एवञ्च सूत्रमपि व्यरचि विभावानुभावव्यभिचारिसंयोगात् रसनिष्पत्तिः इति। तत्र विभावाः के भवन्ति, अनुभावाः के भवन्ति, व्यभिचारिणः के भवन्ति इति जिज्ञासायां तेन 39 भावाः तेन प्रतिपादिताः सन्ति। तेषु स्थायिभावाः 8, सात्विकभावाः 8, व्यभिचारिभावाः 33 एवं रूपेण तेन प्रतिपादिताः। रतिः, हासः, शोकः, क्रोधः, उत्साहः, भयं, जुगुप्सा, विस्मयः एवं रूपेण तत्र 8 स्थायिभावाः उक्ताः सन्ति। तदनन्तरं सात्विकभावाः अपि तेन प्रतिपादिताः। स्तम्भः, प्रलयः, रोमाञ्चः इत्यादयः। एवमेव व्यभिचारिभावाः अपि उक्ताः। निर्वेद, ग्लानि, शङ्का इत्यादि व्यभिचारिभावाः। एते च सामाजिकस्य इत्युक्ते सर्वेषां मनसि वर्तन्ते, जन्मजाताः भवन्ति इति अवगन्तुं शक्यते।
जन्मजाताः इमे कदाचित् सुप्तावस्थायां भवन्ति, अभिनयमाध्यमेन एवमेव वर्णनमाध्यमेन इमे सर्वेपि उद्बुद्धाः भवन्ति। कथम् उद्बुद्धाः भवन्ति इति चेत् शैवाल आवृतं जलं यद्यपि न दृश्यते तथापि शैवालस्य अपनयनेन तत् जलं यदा प्रस्फुटं भवति तद्वदेव अयं रसः प्रस्फुटो भवति सहृदयस्य सामाजिकस्य पाठकस्य मनसि। अयम् आनन्द एव प्रधानः इति तेन प्रतिपादितं भरतेन। तदाधारीकृत्यैव इदं सूत्रं बहुभिः बहुधा व्याख्यातं। तादृशव्याख्यातृषु वर्तते सर्वप्रथमः भवति भट्टलोल्लटः, अनन्तरं भवति श्रीशङ्कुकः, तदनन्तरं भवति भट्टनायकः, तदनन्तरं भवति अभिनवगुप्तः। एतेषां चतुर्णामपि वादाः क्रमशः उत्पत्तिवादः, अनुमितिवादः, भुक्तिवादः, अभिव्यक्तिवादः इति समागताः सन्ति। इतरेषामपि कदाचित् सिद्धान्तानाम् अनुसारेण मया वक्तुं शक्यते इति अभिनवगुप्तः तत्र कथितवान्। एकत्वदर्शनं, द्विधाभिधानं, स्फोटवादः, एकान्तवादः एवं रूपेण तेन सूचना दत्ता। तेषु सम्प्रदायेषु तत्सम्प्रदायानुसारं रसः अनुभूतिगोचरो भवति इति वक्तुं शक्यते। विशेषतः वयं चिन्तयामः तर्हि तत्र भट्टलोल्लटस्य मते मीमांसादर्शनानुसारं तत्र तेन रसः तद्भवति उत्पद्यते इति कथयित्वा सम्यक् उपपादितं। तदनन्तरं कथमिदं जायते इति प्रश्नं कृत्वा यतः वस्तुतः इमे भावाः कुत्र भवन्ति इति चेत् अनुकार्ये भवन्ति रामादिषु इति। तदनन्तरम् इमे भावाः कुत्र अभिनीयते चेत् नटे भवति इति तदाधारेण अस्माभिरनुभूयते इति तेन कथितं। तर्हि कथं वा अनुकार्यनिष्ठः रत्यादिः, कथं वा नटे यद्यपि कृत्रिमतया वर्तते तद्दृष्ट्वा कथं वा रसमनुभवति इत्येवं रूपेण जिज्ञासा जायते इति कृत्वा तस्य समाधानार्थं श्रीशङ्कुकः अनुमितिवादं प्रवर्तितवान्। रसः अनुमीयते, कथमनुमीयते इति चेत् यद्यपि अनुकार्यनिष्ठः रत्यादिभावः अभिनयबलेन कदाचित् नटः अभिनयति, तदभिनयं दृष्ट्वा अस्माभिः अयं पुरोदृश्यमानः नटरूपः दुष्यन्तः शकुन्तलादिविषयकरतिमान् शकुन्तलादिरतिविषयकचेष्टावत्वात् अनुमानेन साधयितुं शक्यते इति चित्रतुरगन्यायेन तत्र विवेचनं कृतं। तर्हि चित्रतुरगन्याये यथा चित्रे विद्यमानः तुरगः कथं वा अयं तुरगः इति वक्तुं न शक्यते, सम्यक् ज्ञानं नास्ति, अयं तुरगो वा न वा इति न सन्देहः, अतः संशयज्ञानं न भवति। अयं तुरगः न इत्यपि न भवति, तुरगः इव इत्यपि न भवति। एवं रूपेण सम्यक् मिथ्या संशय सादृश्यज्ञानेभ्यः भिन्नतया कश्चन भावः तत्र रामादिः नटे अस्माभिरनुमीयते, यथा चित्रे तुरगं दृष्ट्वा तुरगः इति। एवं रूपेण तद्दृष्ट्वा यदि पाठकस्य मनसि जायमानरत्यादिज्ञानमेव रसः इति तेन प्रतिपादितम्। अनन्तरम् अत्रापि अनेके सन्देहाः भवन्ति। अभिनयमाध्यमेन अनुमीयमानः रसः ज्ञानविषयो भवति चेत् आनन्दजनकः कथं भवति, आनन्दः कथम् इति वक्तुं शक्यते इति कथयित्वा अनन्तरं भट्टनायकः स्वकीयं मतं प्रतिपादयन्
वस्तुतः लोके विद्यमानानाम् आनन्दानां मूलं भवति सांख्यदर्शनानुसारं तत्र सत्त्वोद्रेकः। अयं सत्त्वोद्रेकः रजस्तमसि अपनीय समागच्छति। तादृशसत्त्वोद्रेकेण यदि चित्तः प्रकाशः जायते तत्र अन्तर्लीनतया विद्यमानः रत्यादिः प्रकाश्यते। अयमेव भोगः इति कथ्यते, अयमेव रसः इति भट्टनायकः कथयति। तर्हि तत्र कथमिदं जायते? वस्तुतः सीतादिभिः सामाजिकस्य रसिकस्य जनस्य सामान्यजनस्य सम्बन्धः एव नास्ति चेत् कथं सत्त्वोद्रेकः जायते, कथं वा रत्याद्युद्भावः जायते इति प्रश्नं कृत्वा तत्र साधारणीकरणम् इति किञ्चित् समाधानं कृतवान् भट्टनायकः। एवं रूपेण अयं भट्टनायकः भुक्तिवादं प्रवर्तितवान्। तदनन्तरं भुक्तिवादेपि एतादृश सामाजिकानां साधारणीकरणोपायाय एकः व्यापारः अङ्गीकर्तव्यः भवति। कोऽयं व्यापारः चेत् भावनाख्यः व्यापारः। एवं रूपेण अभिधया विभावादयः ज्ञायन्ते, भावनया साधारणीकरणं भवति। तत्र भोगीकृतव्यापारेण च तत्र रसानुभूतिः जायते इति। एवं रूपेण कुत्रापि नास्ति इति किञ्चित् कदाचित् विरोधं दर्शयित्वा असामञ्जस्यं दर्शयित्वा अभिनवगुप्तः व्यञ्जनाख्यव्यापारेणैव साधारणीकरणं, सत्त्वोद्रेकः, तत्र आवरणभङ्गः, रत्यादिज्ञानं जायते इत्येवं रूपेण तत्र प्रतिपादितं भवति। अयमेव अभिव्यक्तिवादः इत्यङ्गीक्रियते। एवं रूपेण समग्रतया वयं पश्यामः, आनन्दः एव हितं भवति। हितेन सहितं हितेन सह वर्तते इति सहितं, सहितस्य भावः साहित्यम् इत्यागतं। तर्हि एतावत्पर्यन्तं नाट्यरसाः इति कथ्यन्ते, नाटकेष्वेव रसः भवति इत्यवगतं। किन्तु इदं नाटकमपि काव्यमेव भवति, दृश्यकाव्यं भवति। दृश्यकाव्ये यथा तत्र तदुच्यते अभिनयादयः भवन्ति, तत्र आङ्गिकाभिनयः, सात्विकाभिनयः, वाचिकाभिनयः, आहार्याभिनयः इत्यादि। एवं रूपेण ते अभिनया एव रसस्य जनकाः भवन्ति, तेनैव रसः जायते इत्यागतं। तर्हि श्रव्यकाव्यान्यपि भवन्ति किल, तेषां विषये किं भवति साहित्यम् इति वक्तव्यं भवति। तर्हि साहित्यं तत्र किं वक्तव्यं? श्रव्यकाव्ये शब्दाः एव भवन्ति, केवलं शब्दाः एव साहित्यमिति वक्तुं न शक्यन्ते, अर्थसहितशब्दाः भवन्ति। एवं रूपेण शब्दार्थौ मिलित्वा यत् काव्यं भवति तदेव काव्यं साहित्यमिति कथ्यते। एवं रूपेण शब्दार्थौ सहितो काव्यम् इति भामहः स्वयं कथितवान्। तदनन्तरवर्तिभिः शब्दार्थौ सहितो काव्यं ननु शब्दार्थौ सालङ्कारो काव्यम् इत्येवं रूपेण अङ्गीकृतवान्। अत्र पश्यन्तु, साहित्यं द्विधा भवति। एकं साहित्यं लक्षणात्मकं साहित्यं, द्वितीयं च लक्ष्यात्मकं साहित्यं। लक्ष्यात्मक अनेकानि लक्ष्याणि दृष्ट्वा सूत्राणि निर्माय तेषु अनुगतधर्मान् स्वीकृत्य लक्षणादि क्रियन्ते। साहित्यशास्त्रे ये लक्षणग्रन्थाः प्रवृत्ताः सन्ति तेषां विभाजनमेवं कर्तव्यं भवति। क्वचित् लक्षणग्रन्थाः केवलं लक्षणान्येव कथयन्ति, यदा भरतस्य नाट्यशास्त्रम्। अनन्तरं केचन लक्षणग्रन्थाः भवन्ति, कदाचित् लक्षणान्यपि भवन्ति, लक्ष्याण्यपि भवन्ति, तेषां समन्वयः क्रियते, तदेकं। तर्हि लक्षणकरणे किं प्रवृत्तिः इति चेत् पश्यन्तु, महाकवयः
तेषु तेषु काव्येषु तेषां काव्येषु कानिचन सूत्राणि कथितवन्तः। यथा शब्दार्थो काव्यमित्यस्य मूलं किम् इति चेत् कालिदासस्य वागर्थाव्यसम्पृक्तौ इत्यत्र वागर्थौ इदं साहित्यं भवति इति तथा कथितवान्। तर्हि शब्दार्थो काव्यमिति तन्मतानुसारम् अवगम्यते। अनन्तरवर्तिभिरपि तत्र तत्र विषयेषु यशश्चरकचम्पूकारः कारेण त्रिमूलकं द्विधोत्थानं पंचशाखं चतुष्ठदं योगं वेत्ति नवच्छायं दशभूमिं सकाव्यवित् इति कथयन् तत्र विशेषतः काव्यनिर्माणाय साहित्यनिर्माणाय शब्दार्थौ भवतः तत्र शब्दः उपरि वर्तमानः अर्थः अन्तः वर्तमानः एवं रूपेण शब्दार्थो द्विमूलकं त्रिधोत्थानं त्रिमूलकम् इत्यस्य कः अर्थः द्विधोत्थानं त्रिमूलकम् इत्यस्य किं कथितं विशेषतः काव्यरचनायै काव्यास्वादाय च सम्यक् पाण्डित्यमपेक्षितम् अनुभवः अपेक्षितः चिन्तनमपि अपेक्षितम् अत एव त्रिभिरेव मिलित्वा तत् काव्यं भवति। सम्यक् पाण्डित्यं भवति स विद्वान् पंडितः इति उच्यते। यदि अयं पंडितः पाण्डित्यवान् भवति इति ज्ञायते एव। अनन्तरं सम्यक् चिन्तनं करोति चेत् स दार्शनिकः भवति। सम्यक् अनुभवं प्राप्नोति चेत् सः लौकिकः सम्यक् व्यवहारवेत्ता इति उच्यते। किन्तु एतत् त्रितयमपि काव्ये भवत्येव एवं रूपेण तेन प्रतिपादितम्। एवमेव महाकाव्यलक्षणे माघोऽपि किं कथयति तत्र चित्रैः अलङ्कारैः यदि उच्यते चेत् तदेव महाकाव्यमिति गच्छते। तत्र व्यूहैस्तदभवद्बलम् इति कथयन् चक्रगोमूत्रिकादिभिः चित्रैः विद्यमानमेव महाकाव्यम् इति महाकाव्यलक्षणमपि कृतम्। एतेन किमागतं ते च कवयः स्वयमेव सम्यक्तया प्रतिपादयितुं चिन्तनं कृत्वा काव्यलक्षणानि कृतवन्तः। तदाधारेणैव समग्रतया वयं काव्यलक्षणं पश्येम तदानीम् इदं वक्तुं शक्यते शब्दार्थौ सहितौ काव्यम् इति काव्यलक्षणं यत् कथितं तत् कालिदासादेव आगतम् इति वक्तुं शक्यते। तदाधारेणैव भामहेन शब्दार्थौ सहितौ काव्यमिति कथितं। तर्हि तदानीं साहित्यशब्दस्य कः अर्थः साहित्यं सहितयोः नाम कयोः इति चेत् शब्दार्थयोः भावः साहित्यम् इत्यागतं। तर्हि हितेन सहितं हितेन सह वर्तते इति सहितः सहितस्य भावः साहित्यम् इति एकत्र। द्वितीयशः किमागतं सहितयोर्भावः साहित्यम् इति द्वितीयं लक्षणमागतम्। इदमेव साहित्यं काव्यशब्देनापि उच्यते। कथमुच्यते पश्यन्तु। मम्मटः काव्यप्रकाशः इति नाम्ना ग्रन्थं रचितवान्। तर्हि काव्यप्रकाशः इत्युक्ते तत्र विद्यमानाः अंशाः भवन्ति। काव्ये ये विषयाः सन्ति तेषां विषये प्रकाशः अस्मिन् अनेन ग्रन्थेन लभ्यते, प्रकारेण ग्रन्थेन क्रियते। इदं काव्यप्रकाशः इति नाम कृतं। तदनन्तरं विश्वनाथः आगत्य साहित्यदर्पणः इति ग्रन्थं लिखितवान्। साहित्यदर्पणेपि के भवन्ति काव्ये विद्यमानाः शब्दार्थविचारः, अनन्तरं रसः, तदनन्तरं रीतिः, तदनन्तरं गुणाः, तदनन्तरं च अलङ्काराः, शब्दालङ्काराः, अर्थालङ्काराश्च एतत् सर्वमपि तेन प्रतिपादितम्। इत्युक्ते काव्यप्रकाशो नाम तस्यैव दर्पणे विद्यमानप्रतिबिम्बरूपः साहित्यदर्पणः भवति। वस्तुतः साहित्यदर्पणे इति नामकरणमेव सूचयति मम्मटेन यत् कथितं तत्
तस्य खण्डनमेव विपरीतक्रमेण मया दर्शयितुं शक्यते इति सूचनार्थमेव साहित्यदर्पणः इति ग्रन्थः लिखितः। तत्र काव्यप्रकाशदर्पणः इति प्रथमं मम्मटस्य काव्यप्रकाशस्य उपरि विश्वनाथेन रचितः। तत् खण्डनं कर्तुमेव अयं ग्रन्थः निर्मितः इत्यवगम्यते। एतावता शब्दार्थयोः भावः साहित्यम् इति साहित्यकाव्ययोः कदाचित् पर्यायवाचिता आगता। तर्हि सहितयोर्भावः साहित्यम् इत्यारभ्य एतावत्पर्यन्तम् इत्युक्ते मम्मटपर्यन्तं तदेव लक्षणम् अनुवर्तमानं वर्तते काश्मीरसाहित्यपरम्परायां। तर्हि काश्मीरसाहित्यपरम्परायाम् एवं भवति चेत् तर्हि केचन शब्दमेव काव्यम् इति शब्द एव काव्यम् इति लक्षितवन्तः। यथा तत्र इष्टार्थव्यवच्छिन्नापदावली काव्यम् इति दण्डी कथितवान्। अनन्तरं वाक्यं रसात्मकं काव्यम् इति विश्वनाथः कथितवान्। रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति जगन्नाथः कथितवान्। एवं रूपेण काव्यलक्षणे तत्र पार्थक्यं दृश्यते। तत्र च अयं निर्णयः कर्तुं शक्यते यथा काश्मीराणां काव्यलक्षणं शब्दार्थो काव्यमिति, तदितरेषां च काव्यलक्षणं शब्दः काव्यमिति। शब्दोऽपि अर्थेन विना न सम्भवति, यतः शब्दार्थयोः नित्यसम्बन्धः औत्पत्तिकस्तु शब्दश्च इत्येवं रूपेण ते कथयन्ति। तर्हि नित्यसम्बन्धः भवति चेत् नित्यसम्बन्धे सति तर्हि अर्थोऽपि तत्र अवश्यं भवत्येव। अत एव इष्टार्थव्यवच्छिन्ना इति अर्थपदं स्वीकृतवान्। एवमेव रमणीयार्थप्रतिपादकः शब्दः काव्यमित्यापि इत्यत्रापि अर्थपदं स्वीकृतवान्। तत् अर्थेन विना शब्दः न सम्भवति इत्येवं तत् वक्तुं शक्यते। एतदतिरिच्यापि भोजादिभिः अपि काव्यलक्षणानि कृतानि। तत्र न शब्दः न वा शब्दार्थो इति कृत्वा रसान्वितं कविः कुर्वन् कीर्तिं प्रीतिं च विन्दति इति कथितवान्। एवं रूपेण काव्यलक्षणानि त्रिधा भवन्ति। शब्दः काव्यमिति केचन, शब्दार्थो काव्यमिति केचन, अनन्तरं तदितिरिक्ततया केवलं तत्र विद्यमानान् अंशान् स्वीकृत्य काव्यलक्षणं तेन प्रतिपादितम् इति एतावता समागतम्। तर्हि मम्मटस्य काव्यलक्षणमस्ति किल, तर्हि मम्मटस्य काव्यलक्षणं च भामहादिभिः यत्कृतं तदेव तदोषौ शब्दार्थौ सगुणावनुलङ्कृति पुनः क्वापि एवं रूपेण लक्षणं कथितं। तत्र विद्यमानेषु काव्यलक्षणघटकपदेषु विचारं कुर्मः चेत् अस्य मूलं कुत्र अस्ति इति अस्माभिः अवगन्तुं शक्यते। एकवारं पश्येम, वागर्थाविव सम्पृक्तौ इति कालिदासस्यैव स्वीकृत्य भामः अपि शब्दार्थो काव्यमिति कथितवान्। तदनन्तरवर्तिभिः अपि ननु शब्दार्थो सालङ्कारो काव्यं, शब्दार्थो सहितौ काव्यम्, एवं रूपेण रुद्रटादिभिः बहुधा प्रपञ्चितं। तस्य मूलं च कालिदासस्य एव भवति। लक्ष्यलक्षणात्मकमेव शास्त्रं भवति। लक्ष्यानि दृष्ट्वा लक्षणानि सम्यक्तया लक्षयित्वा तेषु लक्ष्येषु इमानि लक्षणानि सङ्घटितानि भवन्ति न वा इति विचारः अत्र प्रवर्तितो भवति। इदमेव शास्त्रस्य लक्षणं। तर्हि शास्त्रलक्षणमिदं भवति चेत् तदानीम् इदं वक्तुं शक्यते, तस्य च शास्त्रलक्षणे तत्र लक्षणानि क्रियन्ते। यथा तत्र गन्धवती पृथिवी, गन्धवत्वं पृथिव्याः लक्षणं, कुत्र समन्वयः, एकं कुसुमं, कुसुमे गन्धः अस्ति न वा अस्ति, प्रत्यक्षप्रमाणेन सिद्धं भवति। एवं रूपेण लक्षणं समन्वयः कर्तुं क्रियते। तद्वदेव शब्दार्थौ काव्यम् इति कथयामः चेत् तद् शब्दार्थौ काव्यम् इत्युक्ते वेदेष्वपि गच्छति, अन्यत्रापि गच्छति, शास्त्रेष्वपि गच्छति। तत्रापि शब्दार्थो भवतः इति चेत् सगुणौ गुणाः अपेक्षिताः भवन्ति। गुणाः नाम वस्तुतः गुणसम्प्रदाये अनेके गुणाः चर्चिताः सन्ति। तत्र
सर्वप्रथमं दण्डिना गुणप्रशंसा कृता, तदनन्तरं वामनेन कृतः। तर्हि वामनः शब्दगुणान् 10 अर्थगुणान् 10 एवं रूपेण ग्रहीतवान्। एवं रूपेण कथयित्वा तत्र 10 गुणाः सञ्जाताः। अनन्तरं भोजेन 24 गुणाः स्वीकृताः, केचन विशेषगुणाः अपि स्वीकृताः। एवं रूपेण गुणसम्प्रदाये इमे आचार्याः तत् कथयन्ति। तादृशगुणयुक्तौ शब्दार्थो काव्यम् इति उच्यते। तर्हि गुणाः कति भवन्ति इति प्रश्नः आयाति, गुणाः कुत्र भवन्ति इति प्रश्नः आयाति। तद्विचार्यैव मम्मतः गुणाः आत्मधर्माः भवन्ति, अतः शब्दार्थधर्माः न भवितुमर्हन्ति इति कृत्वा 3 गुणान् अङ्गीकृतवान्। अस्य च मूलम् आनन्दवर्धनस्य ध्वन्यालोक एव। एवं रूपेण तत्र माधुर्यम्, ओजः, प्रसादः इति 3 गुणाः सन्ति। तैः गुणैः सहितौ शब्दार्थो काव्यमिति कथनेन व्याकरणादिशास्त्रसूत्रेषु एवमेव वैदिकमन्त्रेषु विद्यमाना इमे गुणाः सन्ति चेत् काव्यमिति अङ्गीकुर्मः, न सन्ति चेत् काव्यमिति वक्तुं न शक्यते इति तद् निवारणाय इदं कथितवान्। अनन्तरं तत्र गुणशब्दः कस्मात् स्वीकृतः इति प्रश्नः आयाति। एकदा तत्र कैलासपतित्रिपाठिमहाभागाः तेषां प्रवचनम् एकवारं श्रुतं मया। तत्र तैः कथितं दूरीकृता वनलताः, गुणैर्दूरीकृता वनलता वनलता नाम उद्यानादिभिः एवं रूपेण तत्र कथितं भवति। इमे गुणाः सन्ति चेदेव वस्तुतः वनानि सन्ति, इमानि वनानि उद्यानानि। उद्यानलता वनलताभिः दूरीकृता उद्यानलता वनलताभिः। वनलताः अत्यन्तं सुन्दर्यः भवन्ति, उद्यानलताः तथा सुन्दर्यः न भवन्ति। कुतः इति चेत् गुणैः इति। एवमेव अस्माकमुच्चार्यमाणाः शब्दाः तद्गताः अर्थाश्च भिन्ना एव भवन्ति गुणैः। कैः गुणैः इत्युक्ते माधुर्येण, ओजसा, प्रसादेन च। एतत् सहितौ शब्दार्थादेव काव्यम् इत्यागच्छति। तर्हि सगुणैः नाम तददोषौ शब्दार्थौ सगुणैः अनुलङ्कृती पुनः क्वापि इति कथितवान्। अनलङ्कृति इति कथं कथितम् इति चेत् तत्रैव तत् उच्यते सरसिजमनुविद्धं सेवलेनापि रम्यम् इत्यस्मिन् श्लोके किमपि मधुराणां मण्डलम् आकृतीनाम् इत्यत्र यदि आकृतिः अस्ति चेत् तेषाम् अलङ्काराणाम् अपेक्षा एव नास्ति। यदा अभिज्ञानशाकुन्तले शकुन्तला यद्यपि वल्कलमेव धरति, वल्कलं धृत्वा एव अयञ्च तत्र किं भवति, इयञ्च अतीव सुन्दरी भवति। तद्वदेव अलङ्काराः सन्तु न वा सन्तु, एवं रूपेण तत् प्रतिपादितं। तस्मिन् लक्षणे तददोषौ इति कथितवान्। अदोषौ इति पदं कथमागतम् इति चेत् अदोषौ इत्यत्र एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः इति कालिदासस्य कुमारसम्भवस्थश्लोक एव प्रमाणम् इति ते उक्तवन्तः। तदानीम् अनन्तरत्नप्रभवस्य किमन्न सौभाग्यविलोपि जातम् एको हि दोषो। समग्रतया वयं काव्यं लिखितुं निर्दिष्टतया लिखितुं शक्नुमः चेत् तत् निष्कृष्टलक्षणं निर्दिष्टं काव्यं कुत्रापि न भवति। अत एव कदाचित् ञकारो ह्यमेवमेयदरयः तत्राप्यसौ तापसः इति अतीव सुन्दरतया आनन्दवर्धनेन उदाहृतः अयं श्लोकः। तस्मिन् श्लोके दोषाः सन्ति। अविमृष्टविधेयांशदोषः। अविमृष्टविधेयांशदोषेण इदं
ग्रस्तमिति कृत्वा इदं काव्यं न भवितुमर्हति इति विश्वनाथः आक्षेपति। इतः पूर्वमेव मया कथितं काव्यप्रकाशखण्डनमेव तस्य लक्ष्यं विश्वनाथस्य। ध्वनिविषये पुनः आनन्दवर्धनपक्षं स्वीकरोति। तर्हि आनन्दवर्धनपक्षे कदाचित् सः तस्य तिरस्कर्तुं न शक्नोति, पुनः मम्मटे एव आगतः। किन्तु अदोषो इति पदं न देयं, सगुणो इति पदं न देयम्, एवं रूपेण तेन प्रतिपादितं भवति। तत्र तत् सम्पूर्णतया खण्डनं कृत्वा वाक्यं रसात्मकं काव्यमिति आनन्दवर्धनपक्षमेव स्वीकृत्य तद् वाक्यमेव रसात्मकमेव, रस एव काव्यस्यात्मा, काव्यस्यात्मा स एवार्थः तथा चादिकवेः पुरा इति मनसि निधाय रसात्मकं काव्यमिति कथितवान्। तर्हि एतादृश अतिरमणीयाः अपि श्लोकाः काव्यरूपाः कदाचित् लक्षणसमन्विता न भवन्ति, अतः अदोषो पदम् इति न देयम् इति तेन खण्डनं कृतं। किन्तु दोषरहितमपि कदाचित् गुणसहितम् अलङ्काररहितमपि अस्ति चेत् इत्युक्ते अवश्यं काव्यं भवत्येव इत्येतावता आगतं। तर्हि अवश्यं काव्यं भवति इति चेत् तर्हि कीदृशं काव्यम् इति वयं चिन्तयामः। तदानीं रसभरितमस्ति चेत् तत् काव्यं भवति। यदा अस्तमेति कफस्तिमाम् इत्यादि वाक्यान्यपि काव्यानि भवन्ति। तर्हि वाक्यानि कथं भवन्ति चेत् शृङ्गाररसस्य अथवा अन्येषां रसानां कदाचित् इदं वाक्यमपि स्फोरकं भवति इति कृत्वा तत्र काव्यत्वं वर्तते। अधुना प्रश्नः आयाति, मम्मटस्य काव्यलक्षणं निर्दिष्टमिति वयं चिन्तयामः। तर्हि निर्दिष्टकाव्यलक्षणे रसः इति नोक्तं किल इति चेत्, यदि गुणः उच्यते चेत् गुणाः कुत्र तिष्ठन्ति, रसे एव भवन्ति। अतः सगुणौ इत्यनेन सरसौ इत्यपि ग्रहीतुं शक्यते इति तस्य समर्थनं क्रियते। एतावत्पर्यन्तं शब्दार्थौ काव्यम् इति अङ्गीक्रियते चेदेव सहितयोर्भावः साहित्यम् इति व्युत्पत्तिः स्वीकर्तुं शक्यते। तत्र कालिदाससम्मतिरपि वर्तते, अतः सहितयोर्भावः साहित्यम् इति वक्तुं शक्यते। अनन्तरं पुनः अत्रैव कश्चन आग्रहो भवति, केवलं साहित्यं नाम सर्वेषां शास्त्राणां सहभाव एव साहित्यम् इति मदीयः आशयः। कुतः इति चेत् तद् कथ्यते, न सा विद्या न सा कला नाट्याङ्गं यन्न विद्यते। प्रथमतः एव दृश्यकाव्यं श्रव्यकाव्यमिति द्विधा भवति। तत्र दृश्यकाव्यं तु श्रेष्ठं भवति। सन्दर्भेषु दशरूपकं श्रेयः इति वामनः उक्तवान्। तर्हि दशरूपकं नाम नाट्यमेव भवति। तन्नाटकविषये एतत् रसाः भवन्त्येव इति तस्य आशयः अस्ति। तर्हि एवं रूपेण तर्हि अस्ति चेत् तर्हि नाट्ये नाम यद् नाट्याङ्गं विद्या वा कला वा न भवति चेत् तत् कुत्रापि न भवति। अतः नाट्याङ्गं यन्न विद्यते इति कथयित्वा सर्वेषामपि शास्त्राणां विद्यानां सर्वासामपि कलानां समाहाररूप एव साहित्यम् इति वक्तुं शक्यते इति अयम् अभिप्रायः। एतावता सहितस्य भावः साहित्यमिति एकः पक्षः, सहितयोर्भावः साहित्यमिति द्वितीयः पक्षः, सहितानां भावः साहित्यमिति तृतीयः पक्षः। एवं रूपेण साहित्यं भवति। वयं पश्यामः। नाम मदीयम् एकं तत्र आभाणकमिति अहं श्रुतवान् कदाचित्। इदमेव मम अभिप्रायः भवति, समष्टिः सर्वशास्त्राणां साहित्यमभिधीयते। नाम सर्वेषां शास्त्राणां समष्टिरूपमेव साहित्यं भवति। तत्र शास्त्राणि कानि भवन्ति इति चेत्, शास्त्री इति शास्त्रं, शंसनमिति शास्त्रम्, एवं रूपेण द्विधा विभागः भवति। शास्त्री इत्युक्ते इदमित्थं भवेत् इति निश्चयरूपेण कथयति।
नाम गोणी गोपतलिका गौः इत्यादि स्थलेषु गौः अयमेव शब्दः साधु इति शासनं कृत्वा अयं शब्दसाधुत्वासाधुत्वनिर्धारणे व्याकरणं शास्त्रं जातम्। छन्दश्शास्त्रमपि इदं वृत्तम् अस्मिन् लक्षणे समन्वितं भवति इति कृत्वा छन्दश्शास्त्रं भवति। ज्योतिषशास्त्रम् इदम् अयं ग्रहः अत्र भवति एवं रूपेण भवति उपप्लव नाम एते उपरागादयः एवं सम्भवन्ति इति तत् शास्त्रित एवं रूपेण भवति इति सूचयन् तत् शास्त्रं भवति। अपि च फलादेशशास्त्रमपि ज्योतिषं वक्तुं शक्यते। अनन्तरं च अयं शब्दः एवं रूपेण उच्चारणीयः, वर्णः स्वरः एवं रूपेण तत् गच्छते। तत्र वर्णः स्वरः कथं भवेत् इत्यादि रूपेणापि निर्णयं कर्तुं शिक्षाशास्त्रं भवति, व्याकरणशास्त्रं भवति, छन्दः शास्त्रं भवति। निरुक्तम् अस्य शब्दस्य अयम् अर्थः इति निश्चितरूपेण कथयति। तत्र पश्यन्तु, तत्र वृक्षः इति गच्छते। वृक्षशब्दस्य निर्वचनं कुर्वन् किं करोति? वृच्यते इति वृक्षः इति कथयति। वृच्यते नाम यदि वृक्षः वृच्यते नाम कर्च्यते, कर्तनं क्रियते। यदि कर्तनं क्रियते चेदेव अयं वृक्षः इति भवितुमर्हति। यतः उपरि गत्वा वृक्षाकारं धरति, नो चेत् गुल्मरूपेण तिष्ठति। तर्हि अयं वृक्षः इति कथनार्थं तथा तेन प्रतिपादितम् इति तदानीं वृक्षशब्दः भवति। एवं रूपेण निरुक्ते अनेकानि पदानि साधितानि भवन्ति। कथं भवति? पुरुषोदरादीनि यथोपदिष्टम् इतिवत् पुरुषोदरादित्वात् साधु इति एवं रूपेण कदाचित् निपातरूपेण नाम तत् एवं रूपेण गच्छति किल। आख्यात उपसर्ग निपात कर्मप्रवचनीय भेदेन एवं रूपेण भवन्ति, तथा भवन्ति इति इदमपि शास्त्रं भवति। अनन्तरं तत्र अस्ति किल कल्पः इति गच्छते। कल्पशास्त्रानुसारं श्रौतसूत्राणि गृह्यसूत्राणि इमानि सूत्राणि एवं रूपेण कथयित्वा एवं क्रियते चेदेव अयं संस्कारः परिपूर्णो भवति, अयं यागः एवमेव कर्तव्यः इति शास्त्री इति कृत्वा तत् शास्त्रं भवति। तर्हि एतेषां शास्त्राणां षण्णामपि वेदाङ्गरूपेण प्रसिद्धानामपि समन्वयः अत्र भवति। कथं भवति? एवं रूपेण विचारः करणीयः किल। तत्र माघेन कदा निघातस्वरः इति एकः स्वरः तस्मिन् विषये एवं रूपेण तत् भवति इति तेन प्रतिपादितं भवति इति शिक्षाशास्त्रस्य विषयः कथयति। अधादिनाषाढधरः प्रगल्भवाक्। प्रगल्भवाक् इति पदेनैव तस्य वर्णोच्चारणसामर्थ्यं दर्शयति इति कृत्वा शिक्षाशास्त्रस्य समन्वयः अत्र भवति, नाम शिक्षा। अनन्तरं व्याकरणशास्त्रं तद् गच्छते। क्रियासमव्यादे लोट् लोटो हेस्लो वाचितध्वमोः इत्यनेन पुरीमवस्कन्दलुनीः नन्दनम् इत्यादि उदाहरणं दत्तवान्। तर्हि तत्र किमस्ति? वस्तुतः भूतकाले प्रयुज्यते, पुनः पुनः क्रियते चेत् तदानीं लोट् भवति, तत्रापि मध्यमपुरुषः भवति। एवं रूपेण इदं सूत्रं कथयति। क्रियासमव्यादे एवं रूपेण तस्मिन् अधिकारे इदं सूत्रमस्ति। तेन कारणेन अस्य सूत्रस्य अनुसारं माघकवेः अयं श्लोकः उदाहृतः भट्टोजीदीक्षितेन सिद्धान्तकौमुद्यां। पुरीमवस्कन्द इत्यस्य अवचस्कन्द इत्यर्थे मध्यमपुरुषे अवस्कन्द इति प्रयोगं कृत्वा अवचस्कन्द एवं रूपेण जायते इति तद् व्याकरणशास्त्रस्य अनुप्रयोगः अत्र भवति। तर्हि एवं रूपेण व्याकरणशास्त्रमपि समन्वितं भवति। तथा छन्दश्शास्त्रं तु भवत्येव। छन्दांश अनेकानि सन्ति। मात्राच्छन्दांसि भवन्ति, कदाचित् मात्राच्छन्दांसि आर्या उपभेदाः, आर्या सप्तशती इत्यादि ग्रन्थेषु तेषाम् अनुप्रयोगः भवति। एवं रूपेण आर्याशतकं तत्रापि अनेकधा अस्माभिः द्रष्टुं शक्यते। क्षेमेन्द्रेण सुवृत्ततिलके इमानि छन्दांसि
एतेषां कवीनाम् अतीव प्रसिद्धानि भवन्ति, रमणीयानि भवन्ति इत्येवं रूपेण तेन कथितं। तर्हि राजशेखरस्य शार्दूलविक्रीडिते महत् कौशलं वर्तते इति राजशेखरस्य। एवमेव मन्दाक्रान्तात् छन्दसि कालिदासः यदा मेघदूते वंशस्थवृत्ते भारवेः तत्कथितम्। एवं रूपेण छन्दसां तत्तत् भवति। तत्र उच्यते भवभूते शिखरिणी अनर्गलतरङ्गिणी इति कथ्यते। शिखरिण्यां भवभूतिः अत्यन्तं प्रसिद्धा इति एवं रूपेण कथयित्वा पुनः तत्रैव सुवृत्ततिलके तत्तत् छन्दसां तेषु तेषु प्रयोगः कर्तव्यः, तेनैव तत् रसस्फूर्तिः जायते इत्यप्य अनुशासनं तेन कृतं। तर्हि सर्वमपि छन्दश्शास्त्रम् अत्रैव वर्तते। विषम छन्दांस्यपि कदाचित् अस्माभिः रतिविलापे अनन्तरं च अजविलापे विषमछन्दसां वियोगिनीछन्दसः प्रयोगः कृतः। एवं रूपेण समवृत्तानां विषमवृत्तानां अर्धसमवृत्तानां ते रेखात् कलशातपत्रशाखम् इति एतादृशश्लोकानां प्रयोगः अस्माकं साहित्ये नाम काव्ये तत्र अस्ति इति अवगम्यते। तत्रापि छन्दसः समग्रतया तत् कथ्यते। अयमेकः विषयः। अनन्तरं च ज्योतिषशास्त्रविषये तत्र पश्यन्तु, सूर्यस्य परिवेशः भवति, कदाचित् चन्द्रस्यापि परिवेशः दृश्यते। अस्माभिरपि ग्रामीणैरपि श्रामिकजनैरपि एतादृशस्य परिवेशः दृश्यते चेत् चन्द्रस्य दूरे परिवेशः भवति चेत् समीपे वर्षाः भवन्ति इति तेषां कदाचित् अनुभवः। एवमेव समीपे तत्र परिवेशः भवति चेत् तत्रापि किं भवति, दूरे समयानन्तरं वर्षारम्भः किञ्चित् बहु विलम्बेन जायते इति वयं सर्वेपि जानीमः, हालिका अपि जानन्ति। एवं रूपेण चन्द्रसूर्यपरिवेशरूपेण विद्यमानं ज्योतिषशास्त्रस्य खगोलशास्त्रस्य विज्ञानं तदोजसस्तद्यशस्थिताविमौ हृदेति चित्ते कुरुते यदा यदा तनोति भानोः परिवेशकैतवा तथाविधः कुण्डलनां विधोरपि। चन्द्रसूर्यपरिवेशरूपं ज्योतिषसम्प्रदायम् अत्र आनीतवान्। एवमेव उपरागविषये राहुमुक्त इवोडुरात् वाल्मीकेः प्रयोगः। हनुमान् यदा तत्र लङ्कां गच्छन् कदाचित् सुरसायाः मुखे प्रविष्टः पुनः प्रतिनिवृत्तः इति राहुमुक्त इवोडुरात् इति उपरागविषये तेनापि प्रतिपादितं। कालिदासेनापि सुरद्विषश्चान्द्रमसि सुधेवा इति उपमानं दत्त्वा ज्योतिषशास्त्रस्य अनुप्रवेशः कृतः। एवमेव कालिदासस्यैव तत्र भवति, कदा तत्र अयं समयः कः जातः इति निर्धारणार्थं काप्यभिक्षा तयोरासीत् चित्रा चन्द्रमसोरिव यदि विशाखे शशाङ्खलेखामनुवर्तेते। एवं रूपेण ज्योतिषशास्त्रविषयान् तदा तदा अस्माकं लक्ष्यग्रन्थेषु दृश्यन्ते एव। अतः ज्योतिषशास्त्रस्यापि अनुप्रयोगः साहित्ये सम्भवति। एवमेव निरुक्तविषये वयं जानीमः, क्षतात् त्रायते इति क्षत्रशब्दः इति कालिदास एव लिखति। क्षतात् त्रायते इति क्षत्रियः भवति, अहं क्षत्रियो भवामि, अस्य अधुना नन्दिन्याः क्षतं जातं, तत् त्राणं मया न क्रियते चेत् मम क्षत्रियत्वमेव विनश्यति इत्येवं रूपेण विग्रहवाक्यं दर्शयित्वा निरुक्तस्य विषयम् अनुप्रीणन्ति। एवमेव उमाशब्दस्य विषये तत्र तपसः मा एवं रूपेण संबोधने मा गच्छ इति उमेति एवं रूपेण ते कथितवन्तः इत्यपि दर्शयति। तर्हि एवं रूपेण पार्वती एव तथापि तेन दर्शितं भवति। एतादृशनृत्यस्य अंशाः अपि अत्र द्रष्टुं शक्यन्ते।
तर्हि कल्पशास्त्रं भवति किल, कल्पशास्त्रे तेन अस्माकं कविभिः तत्र तत्र प्रयुक्ताः सन्ति कल्पशास्त्रीयविषयाः। तदुच्यते वस्तुतः अभिज्ञानशाकुन्तले दुष्यन्तस्य प्रवेशसमये कदाचित् वैखानसः आगत्य तत्र दैवमस्याः प्रतिकूलं शमयितुं स्वमतीर्थं गतः एवं रूपेण कथयति। तर्हि स्वामतीर्थमेव कथं गतः इति चेत् अस्माकं वैवाहिकप्रसङ्गे कश्चन विषयः वर्तते, एकः मन्त्रोऽपि भवति, तत् भवति प्रायः सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः तृतीयः अग्निष्टेपतिः अनन्तरं चतुर्थः मानवः भवति। अधुना अयं प्रसङ्गः सोमतीर्थं गतः इत्यस्मिन् विषये सोमतीर्थशब्देन तेन प्रतिपादितः भवति। अप्सरस्तीर्थं गच्छता तत्र अङ्गुलीकं प्रभ्रष्टम् इति चतुर्थे पञ्चमे अङ्केऽपि दृश्यते। तत्र हिमालयेषु अनेकानि तीर्थानि भवन्ति। किमर्थमयं समतीर्थमेव गतः इत्यत्र विशेषतः स्त्रीणां प्रथमावस्थायां चन्द्रः अधिदेवता भवति, मनोविकासः बालिकानां सम्यक् जायते, तदनन्तरं गन्धर्वः अधिपतिः भवति, गन्धर्व तत्र अधिष्ठानविद्याः काश्चन सन्ति, कास्ताः विद्याः इति चेत् गान्धर्वं भवति, अनन्तरं तत् युक्तं नाट्यादिकं भवति, तत्सर्वमपि गन्धर्व अधिष्ठानदेवता समये एव बालिकानां कलासु अभिरुचिः जायते। एवमेव अग्निः तदनन्तरम् अग्निरजोदर्शनम् इत्यादिकं भवति, अयम् अपरः विषयः। अनन्तरं च अयं च मनुष्यः चतुर्थः भवति इति एवं रूपेण तत् प्रतिपादितम्। एवं रूपेण गृह्यादिष्वपि श्रौतादिष्वपि तत्र धूमावच्छिन्नदृष्टेरपि यजमानस्य आहुतिः पावके एव पतिता इति कथयति। अनन्तरं श्रद्धा वित्तं विधिश्चेति हृदयं वशमागतम् इत्यपि कथयति। इत्युक्ते श्रौतविषये कदाचित् श्रद्धा वित्तं विधिः एवं त्रयः भवन्ति। श्रद्धा नाम गुरुवचनेषु वेदवाक्येषु श्रद्धा, अनन्तरम् अर्थी समर्थो विद्वान् जातपुत्रः जातपुत्रः कृष्णकेशः अग्नीनाथधीता इति वाक्यमस्ति। तदनुरूपेण वित्तमपेक्षितम्। अर्थी इति प्रथमतः यजमानस्य इत्युक्ते यागं कर्तुः अधिकारः अग्निः, अर्थः धनम्। अत एव तत्रापि तेन प्रतिपादितं भवति श्रद्धा वित्तं विधिश्चेति तृतीयं वर्षमागतम्। अधुना शकुन्तला दुष्यन्तः भरतः एवं रूपेण त्रयः सन्ति तत्र प्रतिपादयति। एवं रूपेण कदाचित् श्रौतसूत्राणामपि भवति। अनन्तरं च अग्निशरणं प्रविष्टः इति कथयन् अमीं वेदीं परितः कृत्तधिष्ण्याः समित्वन्तः प्रान्तसंस्तीर्णदर्भाः एवं वैखानस्त्वां पावकः पावयन्तु एवं रूपेण तत्र प्रतिपादितं भवति। वैतानास्त्वां पावकः पावयन्तु अत्रापि वर्तते। गृह्यसूत्रेषु कदाचित् श्रौतसूत्रेषु स्मार्तसूत्रेषु तत्र विषयेषु कर्मकाण्डादिकमपि तेन प्रतिपादितं भवति। यदा तु अग्नेः शरणं प्रविष्टः अग्निः प्रविष्टः कण्वः अग्निः त्वां रक्षतु। इयमग्निः त्रिधा भवति, त्रेताग्निरिति गच्छते। आहवनीयं गार्हपत्यं दक्षिणाग्निः इति, अतः वैतानाः इति बहुवचनं प्रयुज्य दृश्यसूत्र अनुसन्धानमपि तेन कृतं वर्तते। एवं लक्ष्येषु अस्माभिः द्रष्टुं शक्यते। एवम् अस्माभिः सम्यक् अवगन्तव्यं भवति। अतः शिक्षायाः, व्याकरणस्य, छन्दश्शास्त्रस्य, ज्योतिषशास्त्रस्य, अनन्तरं निरुक्तस्य, तदनन्तरं
कल्पस्य एतेषां षण्णामपि शास्त्राणाम् अनुप्रयोगः अत्र वर्तते इति कृत्वा प्रायः अस्माभिः सर्वेषां शास्त्राणां समाहाररूपम् इदं साहित्यम् इति अवगन्तुं शक्यते। तत्र एतादृशरूपेण सहितस्य भावः साहित्यं, हितशब्देन उपदेशः अपि गृह्यते, कान्तासंहितया उपदेशः इत्यपि स्वीकर्तुं शक्यते, सरसतया उपदेशः क्रियते, रघुसंहितया वेदैः क्रियते, सुहृत्संहितया शास्त्रपुराणादिभिः क्रियते, कान्तासंहितया सरसतया काव्येन क्रियते। यदि इतरेषां शास्त्राणां यत् प्रयोजनमस्ति तत् प्रयोजनम् अत्रैव भवति इत्येतावता सिद्ध्यति। ततः एवं रूपेण साहित्यस्य व्युत्पत्तिप्रदर्शनपूर्वकं साहित्यं नाम सहितस्य भावः, सहितयोर्भावः, सहितानां भावः इति त्रिधापि समन्वयितुं शक्यते। अधुना एतादृशम् अवकाशं कल्पितवान् अस्माकमेव चिरञ्जीवी अथवा अस्माकं मत्तः कदाचित् चिरञ्जीवी इति कथयामि राजकुमारः, तस्मै धन्यवादं समर्प्य अवकाशं दत्तविभ्यः सर्वेभ्यः श्रोतृभ्यः अपि अभिनन्दनपूर्वकं विरमामि। धन्यवादः।